चन्द्रमा अप्स्वा अन्तरासु पर्णो धावते गिरि नवो हिरण्यनेमयः पदम् विन्दन्ति विद्युतो वित्तम् मे अस्य रोदसी अर्थविद्वावो अर्थिराजायायुपते पतिम् तुञ्जाले वृष्ट्यम् वयः परिदाय रसम् दुहे वित्तम् मे अस्य रोदसी मोढुले वा अदस्वा अरवपादिदिवस्परि मासोऽप्यस्य सम्भुवः सूरे भूमकदाचरवित्तम् मे अस्य रोदसी यज्ञम् पृच्छाम्यवमम् सदद्धूतो विवोचति वरदम् पूर्व्यम् गतम् कस्तद्बिभर्तिनूतनो वित्तम् मे अस्य रोदसी अमीये देवास्तन दृष्ट्वा लोचने दिवः तद्वऋतम् गतनृतम् पप्रत्रबाहोजर्वित्तम् मे अस्य रोदसी तद्वऋतस्य धर्मसि कद्वरुणस्य दक्षिणम् कदर्यम् नो महस्पथाधिक्रामे मधूढ्यो वित्तम् मे अस्य रोदसी अहङ्गो अस्मयः पुरा सुदेवताभिकानीचित् तम्माव्यञ्चाभ्यो ओ मृगो न दृष्टजम् मृगम् वित्तम् मे अस्य रोदसी सम्मादपन्त्यभितः सपत्नीरिव वर्षवः मूषो न शिष्टाव्याजन्ति माध्यस्तोतारम् केशदक्रतो वित्तम् मे अस्य रोदसी अमीये सप्तरश्मयस्तत्रामेनाभिराजता त्रितस्तद्वेदाभ्यः सदा वित्ताय रेभति वित्तम् मे अस्य रोदसी अमीये पञ्चोक्षणो मध्ये तस्तुर्महो दिवः देवत्राणुप्रवाच्यम् सध्रीजीनानि वा मृदुर्वित्तम् मे अस्य रोदसी सुपर्णायेता सते मध्य आरोधाने दिवः देशे धन्ति पथो मृगन्तरम् वञ्जःपतीरपो वित्तम् मे अस्य रोदसी नव्यन्तदुःख्यम् हितम् देवासस्वप्रवाचनम् हृदमर्षन्ति सिन्धवः सत्यन्तातानसूर्यो वित्तम् मे अस्य रोदसी आज्ञेकवत्यदुःख्यम् देवेष्वस्याप्यम् सरस्वत्तोमनुष्पदा देवान्यक्षिविदुष्टरो वित्तम् मे अस्य रोदसी सत्तो होतामनुष्पदा देवा अच्छा विदुष्टरः अग्निर्हव्यासूषोदति देवो देवेषु मे धीरो वित्तम् मे अस्य रोदसी ब्रह्मा गृणोति वरुणो गातुमिदम् तमीमहे व्योर्नोति हृदामतिम् नव्यो जायतामृतम् वित्तम् मे अस्य रोदसी असौ यः पन्था आदित्यो दिविप्रवाच्यम् कृतः न स देवाधिक्रमेतम् मर्ता सो न पश्यत वित्तम् मे अस्य रोदसी श्रियः कूपेव हितो देवान् भूतये तच्छस्राव बृहस्पतिः